अथ श्री गोपालकवचम्। श्री गणेशाय नमः। श्रीनारद उवाच इन्द्राद्यमरवर्गेषु ब्रह्मण्यत्परमाद्भुतम् अक्षयं कवचं नाम कथयस्व मम प्रभो। यद्धृत्वा कर्ण्यवीरस्तो त्रैलोक्यविजयी भवेत्। ब्रह्मोवाच शृणुपुत्र मुनिश्रेष्ठ कवचं परमाद्भुतम् इन्द्रादिदेववृन्दैश्च नारायणमुखाच्युतम्। त्रैलोक्यविजयस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दो देवता च सदा नारायणः प्रभुः। विनियोगः ॐ अस्य श्री त्रैलोक्यविजयाक्षय कवचस्य प्रजापतिर्षिः अनुष्टुप्छन्दः श्रीनारायणः परमात्मा देवता परमार्थकाममोक्षार्थे पाठे विनियोगः। पादौ रक्षतु गोविन्दो जङ्घे पातु जगत्प्रभुः। ऊरुद्वौ केशवः पातु कटी दामोदरस्ततः। वदनं श्रीहरिः पातु नाडीदेशं च मेच्युतः। वामपार्श्वं तथा विष्णुर्दक्षिणं च सुदर्शनः। बाहुमूले वासुदेवो हृदयं च जनार्दनः। कण्ठं पातु वराहश्च कृष्णश्च मुखमण्डलम्। कर्णौ मे माधवः पातु ऋषिकेशश्च नासिके। नेत्रे नारायणः पातु ललाटं गरुडध्वजः। कपोलं केशवः पातु चक्रपाणिः शिरस्तथा। प्रभाते माधवः पातु मध्याह्ने मधुसूदनः। दिनान्ते दैत्यनाशश्च रात्रौ रक्षतु चन्द्रमाः। पूर्वस्यां पुण्डरीकाक्षो वायव्यां च जनार्दनः। इति ते कथितं वत्स सर्वमन्त्रौघविग्रहम्। तव स्नेहान्मयाख्यातं न वक्तव्यं तु कस्यचित्। कवचं धारयेद्यस्तो साधको दक्षिणे भुजे। देवा मनुष्या गन्धर्वा यज्ञास्तस्य न संशयः। योषित्वामभुजे चैव पुरुषो दक्षिणे भुजे। ब्रूयात् कवचं पुण्यं सर्वसिद्धियुतो भवेत्। कण्ठे यौ धारयेदेतत् कवचं मत्स्वरूपिणम्। युद्धे जयमवाप्नोति द्यूते वादे च साधकः। सर्वथा जयमाप्नोति निश्चितं जन्म जन्मनि। अपुत्रो लभते पुत्रं रोगनाशस्तथा भवेत्। सर्वतापप्रमुक्तश्च विष्णुलोकं स गच्छति। इति गणेशाय नमः। श्रीनारद उवाच इन्द्राद्यमरवर्गेषु ब्रह्मण्यत्परमाद्भुतम् अक्षयं कवचं नाम कथयस्व मम प्रभो। यद्धृत्वा कर्ण्यवीरस्तो त्रैलोक्यविजयी भवेत्। ब्रह्मोवाच शृणुपुत्र मुनिश्रेष्ठ कवचं परमाद्भुतम् इन्द्रादिदेववृन्दैश्च नारायणमुखाच्युतम्। त्रैलोक्यविजयस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दो देवता च सदा नारायणः प्रभुः। विनियोगः ॐ अस्य श्री त्रैलोक्यविजयाक्षय कवचस्य प्रजापतिर्षिः अनुष्टुप्छन्दः श्रीनारायणः परमात्मा देवता परमार्थकाममोक्षार्थे पाठे विनियोगः। पादौ रक्षतु गोविन्दो जङ्घे पातु जगत्प्रभुः। ऊरुद्वौ केशवः पातु कटी दामोदरस्ततः। वदनं श्रीहरिः पातु नाडीदेशं च मेच्युतः। वामपार्श्वं तथा विष्णुर्दक्षिणं च सुदर्शनः। बाहुमूले वासुदेवो हृदयं च जनार्दनः। कण्ठं पातु वराहश्च कृष्णश्च मुखमण्डलम्। कर्णौ मे माधवः पातु ऋषिकेशश्च नासिके। नेत्रे नारायणः पातु ललाटं गरुडध्वजः। कपोलं केशवः पातु चक्रपाणिः शिरस्तथा। प्रभाते माधवः पातु मध्याह्ने मधुसूदनः। दिनान्ते दैत्यनाशश्च रात्रौ रक्षतु चन्द्रमाः। पूर्वस्यां पुण्डरीकाक्षो वायव्यां च जनार्दनः। इति ते कथितं वत्स सर्वमन्त्रौघविग्रहम्। तव स्नेहान्मयाख्यातं न वक्तव्यं तु कस्यचित्।
कवचं धारयेद्यस्तो साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा यज्ञास्तस्य न संशयः योषित्वामभुजे चैव पुरुषो दक्षिणे भुजे ब्रूयात् कवचं पुण्यं सर्वसिद्धियुतो भवेत् कण्ठे यौ धारयेदेतत् कवचं मत्स्वरूपिणम् युद्धे जयमवाप्नोति द्यूते वादे च साधकः सर्वथा जयमाप्नोति निश्चितं जन्म जन्मनि अपुत्रो लभते पुत्रं रोगनाशस्तथा भवेत् सर्वतापप्रमुक्तश्च विष्णुलोकं स गच्छति इति गणेशाय नमः। श्रीनारद उवाच इन्द्राद्यमरवर्गेषु ब्रह्मण्यत्परमाद्भुतम् अक्षयं कवचं नाम कथयस्व मम प्रभो यद्धृत्वा कर्ण्यवीरस्तो त्रैलोक्यविजयी भवेत्। ब्रह्मोवाच शृणुपुत्रमुनिश्रेष्ठ कवचं परमाद्भुतम् इन्द्रादिदेववृन्दैश्च नारायणमुखाच्युतम् त्रैलोक्यविजयस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दो देवता च सदा नारायणः प्रभुः। विनियोगः ॐ अस्य श्रीत्रैलोक्यविजयाक्षयकवचस्य प्रजापतिर्ऋषिः अनुष्टुप्छन्दः श्रीनारायणः परमात्मा देवता परमार्थकाममोक्षार्थे पाठे विनियोगः। पादौ रक्षतु गोविन्दो जङ्घे पातु जगत्प्रभुः ऊरुद्वौ केशवः पातु कटी दामोदरस्ततः वदनं श्रीहरिः पातु नाडी देशं च मेच्युतः वामपार्श्वं तथा विष्णुर्दक्षिणं च सुदर्शनः बाहुमूले वासुदेवो हृदयं च जनार्दनः कण्ठं पातु वराहश्च कृष्णश्च मुखमण्डलम् कर्णो मे माधवः पातु ऋषिकेशश्च नासिके नेत्रे नारायणः पातु ललाटं गरुडध्वजः कपोलं केशवः पातु चक्रपाणिः शिरस्तथा प्रभाते माधवः पातु मध्याह्ने मधुसूदनः दिनान्ते दैत्यनाशश्च रात्रौ रक्षतु चन्द्रमाः पूर्वस्यां पुण्डरीकाक्षो वायव्यां च जनार्दनः इति ते कथितं वत्स सर्वमन्त्रौघविग्रहम् तव स्नेहान्मयाख्यातं न वक्तव्यं तु कस्यचित् कवचं धारयेद्यस्तो साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा यज्ञास्तस्य न संशयः योषित्वामभुजे चैव पुरुषो दक्षिणे भुजे ब्रूयात् कवचं पुण्यं सर्वसिद्धियुतो भवेत् कण्ठे यौ धारयेदेतत् कवचं मत्स्वरूपिणम् युद्धे जयमवाप्नोति द्यूते वादे च साधकः सर्वथा जयमाप्नोति निश्चितं जन्म जन्मनि अपुत्रो लभते पुत्रं रोगनाशस्तथा भवेत् सर्वतापप्रमुक्तश्च विष्णुलोकं स गच्छति इति गणेशाय नमः। श्रीनारद उवाच इन्द्राद्यमरवर्गेषु ब्रह्मण्यत्परमाद्भुतम् अक्षयं कवचं नाम कथयस्व मम प्रभो यद्धृत्वा कर्ण्यवीरस्तो त्रैलोक्यविजयी भवेत्। ब्रह्मोवाच शृणुपुत्रमुनिश्रेष्ठ कवचं परमाद्भुतम् इन्द्रादिदेववृन्दैश्च नारायणमुखाच्युतम् त्रैलोक्यविजयस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दो देवता च सदा नारायणः प्रभुः। विनियोगः ॐ अस्य श्रीत्रैलोक्यविजयाक्षयकवचस्य प्रजापतिर्ऋषिः अनुष्टुप्छन्दः श्रीनारायणः परमात्मा देवता परमार्थकाममोक्षार्थे पाठे विनियोगः। पादौ रक्षतु गोविन्दो जङ्घे पातु जगत्प्रभुः ऊरुद्वौ केशवः पातु कटी दामोदरस्ततः वदनं श्रीहरिः पातु नाडी देशं च मेच्युतः वामपार्श्वं तथा विष्णुर्दक्षिणं च सुदर्शनः बाहुमूले वासुदेवो हृदयं च जनार्दनः कण्ठं पातु वराहश्च कृष्णश्च मुखमण्डलम् कर्णो मे माधवः पातु ऋषिकेशश्च नासिके नेत्रे नारायणः पातु ललाटं गरुडध्वजः कपोलं केशवः पातु चक्रपाणिः शिरस्तथा
प्रभाते माधवः पातु मध्याह्ने मधुसूदनः दिनान्ते दैत्यनाशश्च रात्रौ रक्षतु चन्द्रमाः पूर्वस्यां पुण्डरीकाक्षो वायव्यां च जनार्दनः इति ते कथितं वत्स सर्वमन्त्रौघविग्रहम् तव स्नेहान्मयाख्यातं न वक्तव्यं तु कस्यचित् कवचं धारयेद्यस्तो साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा यज्ञास्तस्य न संशयः योषित्वामभुजे चैव पुरुषो दक्षिणे भुजे ब्रूयात् कवचं पुण्यं सर्वसिद्धियुतो भवेत् कण्ठे यौ धारयेदेतत् कवचं मत्स्यरूपिणम् युद्धे जयमवाप्नोति द्यूते वादे च साधकः सर्वथा जयमाप्नोति निश्चितं जन्म जन्मनि अपुत्रो लभते पुत्रं रोगनाशस्तथा भवेत् सर्वतापप्रमुक्तश्च विष्णुलोकं स गच्छति इति गणेशाय नमः। श्रीनारद उवाच इन्द्राद्यमरवर्गेषु ब्रह्मण्यत्परमाद्भुतम् अक्षयं कवचं नाम कथयस्व मम प्रभो यद्धृत्वा कर्ण्यवीरस्तो त्रैलोक्यविजयी भवेत् ब्रह्मोवाच शृणुपुत्रमुनिश्रेष्ठ कवचं परमाद्भुतम् इन्द्रादिदेववृन्दैश्च नारायणमुखाच्छ्रुतम् त्रैलोक्यविजयस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दो देवता च सदा नारायणः प्रभुः विनियोगः ॐ अस्य श्रीत्रैलोक्यविजयाक्षयकवचस्य प्रजापतिर्ऋषिः अनुष्टुप्छन्दः श्रीनारायणः परमात्मा देवता परमार्थकाममोक्षार्थे पाठे विनियोगः पादौ रक्षतु गोविन्दो जङ्घे पातु जगत्प्रभुः ऊरुद्वौ केशवः पातु कटी दामोदरस्ततः वदनं श्रीहरिः पातु नाडी देशं च मेच्युतः वामपार्श्वं तथा विष्णुर्दक्षिणं च सुदर्शनः बाहुमूले वासुदेवो हृदयं च जनार्दनः कण्ठं पातु वराहश्च कृष्णश्च मुखमण्डलम् कर्णौ मे माधवः पातु ऋषिकेशश्च नासिके नेत्रे नारायणः पातु ललाटं गरुडध्वजः कपोलं केशवः पातु चक्रपाणिः शिरस्तथा प्रभाते माधवः पातु मध्याह्ने मधुसूदनः दिनान्ते दैत्यनाशश्च रात्रौ रक्षतु चन्द्रमाः पूर्वस्यां पुण्डरीकाक्षो वायव्यां च जनार्दनः इति ते कथितं वत्स सर्वमन्त्रौघविग्रहम् तव स्नेहान्मयाख्यातं न वक्तव्यं तु कस्यचित् कवचं धारयेद्यस्तो साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा यज्ञास्तस्य न संशयः योषित्वामभुजे चैव पुरुषो दक्षिणे भुजे ब्रूयात् कवचं पुण्यं सर्वसिद्धियुतो भवेत् कण्ठे यौ धारयेदेतत् कवचं मत्स्यरूपिणम् युद्धे जयमवाप्नोति द्यूते वादे च साधकः सर्वथा जयमाप्नोति निश्चितं जन्म जन्मनि अपुत्रो लभते पुत्रं रोगनाशस्तथा भवेत् सर्वतापप्रमुक्तश्च विष्णुलोकं स गच्छति इति गणेशाय नमः। श्रीनारद उवाच इन्द्राद्यमरवर्गेषु ब्रह्मण्यत्परमाद्भुतम् अक्षयं कवचं नाम कथयस्व मम प्रभो यद्धृत्वा कर्ण्यवीरस्तो त्रैलोक्यविजयी भवेत् ब्रह्मोवाच शृणुपुत्रमुनिश्रेष्ठ कवचं परमाद्भुतम् इन्द्रादिदेववृन्दैश्च नारायणमुखाच्छ्रुतम् त्रैलोक्यविजयस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दो देवता च सदा नारायणः प्रभुः विनियोगः ॐ अस्य श्रीत्रैलोक्यविजयाक्षयकवचस्य प्रजापतिर्ऋषिः अनुष्टुप्छन्दः श्रीनारायणः परमात्मा देवता परमार्थकाममोक्षार्थे पाठे विनियोगः पादौ रक्षतु गोविन्दो जङ्घे पातु जगत्प्रभुः ऊरुद्वौ केशवः पातु कटी दामोदरस्ततः वदनं श्रीहरिः पातु नाडी देशं च मेच्युतः वामपार्श्वं तथा विष्णुर्दक्षिणं च सुदर्शनः बाहुमूले वासुदेवो हृदयं च जनार्दनः
कंठं पातु वराहश्च कृष्णश्च मुखमण्डलम् कर्णो मे माधवः पातु ऋषिकेशश्च नासिके नेत्रे नारायणः पातु ललाटं गरुडध्वजः कपोलं केशवः पातु चक्रपाणिः शिरस्तथा प्रभाते माधवः पातु मध्याह्ने मधुसूदनः दिनान्ते दैत्यनाशश्च रात्रौ रक्षतु चन्द्रमाः पूर्वस्यां पुण्डरीकाक्षो वायव्यां च जनार्दनः इति ते कथितं वत्स सर्वमन्त्रौघविग्रहम् तव स्नेहान्मयाख्यातं न वक्तव्यं तु कस्यचित् कवचं धारयेद्यस्तो साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा यज्ञास्तस्य न संशयः योषित्वामभुजे चैव पुरुषो दक्षिणे भुजे ब्रूयात् कवचं पुण्यं सर्वसिद्धियुतो भवेत् कण्ठे यौ धारयेदेतत् कवचं मत्स्यरूपिणम् युद्धे जयमवाप्नोति द्यूते वादे च साधकः सर्वथा जयमाप्नोति निश्चितं जन्म जन्मनि अपुत्रो लभते पुत्रं रोगनाशस्तथा भवेत् सर्वतापप्रमुक्तश्च विष्णुलोकं स गच्छति इति ब्रह्मसंहितोक्तं श्रीगोपालाक्षयकवचं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीनारद उवाच इन्द्राद्यमरवर्गेषु ब्रह्मण्यत्परमाद्भुतम् अक्षयं कवचं नाम कथयस्व मम प्रभो यद्धृत्वा कर्ण्यवीरस्तु त्रैलोक्यविजयी भवेत्। ब्रह्मोवाच शृणुपुत्रमुनिश्रेष्ठ कवचं परमाद्भुतम् इन्द्रादिदेववृन्दैश्च नारायणमुखाच्युतम् त्रैलोक्यविजयस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दो देवता च सदा नारायणः प्रभुः। विनियोगः ॐ अस्य श्रीत्रैलोक्यविजयाक्षयकवचस्य प्रजापतिर्ऋषिः अनुष्टुप्छन्दः श्रीनारायणः परमात्मा देवता परमार्थकाममोक्षार्थे पाठे विनियोगः। पादौ रक्षतु गोविन्दो जङ्घे पातु जगत्प्रभुः ऊरुद्वौ केशवः पातु कटी दामोदरस्ततः वदनं श्रीहरिः पातु नाडीदेशं च मेच्युतः वामपार्श्वं तथा विष्णुर्दक्षिणं च सुदर्शनः बाहुमूले वासुदेवो हृदयं च जनार्दनः कण्ठं पातु वराहश्च कृष्णश्च मुखमण्डलम् कर्णो मे माधवः पातु ऋषिकेशश्च नासिके नेत्रे नारायणः पातु ललाटं गरुडध्वजः कपोलं केशवः पातु चक्रपाणिः शिरस्तथा प्रभाते माधवः पातु मध्याह्ने मधुसूदनः दिनान्ते दैत्यनाशश्च रात्रौ रक्षतु चन्द्रमाः पूर्वस्यां पुण्डरीकाक्षो वायव्यां च जनार्दनः इति ते कथितं वत्स सर्वमन्त्रौघविग्रहम् तव स्नेहान्मयाख्यातं न वक्तव्यं तु कस्यचित् कवचं धारयेद्यस्तो साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा यज्ञास्तस्य न संशयः योषित्वामभुजे चैव पुरुषो दक्षिणे भुजे ब्रूयात् कवचं पुण्यं सर्वसिद्धियुतो भवेत् कण्ठे यौ धारयेदेतत् कवचं मत्स्यरूपिणम् युद्धे जयमवाप्नोति द्यूते वादे च साधकः सर्वथा जयमाप्नोति निश्चितं जन्म जन्मनि अपुत्रो लभते पुत्रं रोगनाशस्तथा भवेत् सर्वतापप्रमुक्तश्च विष्णुलोकं स गच्छति इति ब्रह्मसंहितोक्तं श्रीगोपालाक्षयकवचम्।